साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। दृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनिवाजया बहुरिवोद्भूतं यथा निद्रया। साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये श्री गुरुदिव्यचरणारविन्दाभ्यां नमः। नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशऋषिभ्यो अस्मद्गुरुभ्यो नमो नमः। ॐ ध्यानम् अग्निर्वैश्वानरो वह्निर्वीर्यहोत्रो धनञ्जयः चित्रपीठयो निर्ज्वलनाजातवेदास्तनो नपादे सुष्मा कृष्णवत्मा शोचिष्केश उरुत्पुधः आश्रयाशारहद्धानः प्रशानः पावकानलः रोहिताश्वो वाजुसखः शिखिवाः सुसुक्षणिः हिरण्यरेदाहुतभुक्तहनाः व्यवाहनः शुक्रश्चित्रभानुर्विभावसु सुतरत्तित्तमौर्वस्तु भागवामणमाननः वर्जिर्हेदिशिखास्त्रिगम् त्रिशस्फुलिन्दाग्निगणः सन्तापः सन्वरः समौ उल्कास्यान्निर्जगज्वाला भूजिर्भजितभस्मनि चारारक्षाददावस्तुतपावनहुताशनः यज्ञपुरुषाय नमः। ध्यायामि अक्षतలు తీసుకోండి। ఓం నమః సర్వభూతానాం సాధనాయ మహాత్మనే ఏకద్విబంధశక్త్యాయ రాజసూరేశనాత్మనే ఆవాహయాస్మధా సమేత యజ్ఞపురుషాయ నమః। ఆవాహయామి। ఓం నమః సమస్తదేవానాం మృత్యుగాయ సువర్చసే शुक्ररूपाय जगतामशेषाणां स्थितिप्रदः स्वाहा स्वधा समेत यज्ञपुरुषाय नमः। नवरत्नखचितसिंहासनार्थं पुष्पं समर्पयामि। ॐ स्वं मुखं सर्वदेवानां त्वयात्तुं भगवन् हविः तेन यज्ञखिलान् देवान् त्वप्राणाः सर्वदेवताः स्वधा समेत यज्ञपुरुषाय नमः। पाद्यं समर्पयामि। भूतं हविस्त्वय्यमलमेधत्वमुपगच्छति ततश्च जलरूपेण परिणाममुपैति तत् स्वाहा स्वधा समेत यज्ञपुरुषाय नमः। अर्घ्यं समर्पयामि। तेनाखिलौषधेयं न भवत्यनिलसारथे ओषधीभिरशेषाभिस्सुगन्धीवति गन्धवः स्वाहा स्वधा समेत यज्ञपुरुषाय नमः। मुखे आचमनीयं समर्पयामि। ॐ विदम्बलेन रायज्ञान् त्वत्सृष्टा स्वौषधीषुता यज्ञैर्देवास्तथा दैत्यास्तत्त्वत्रक्षांसि पावकाः स्वधा समेत यज्ञपुरुषाय नमः। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। वस्त्रम् ॐ आप्यायन्ते च ते यज्ञास्मदाधाराहुताशना अतः सर्वस्य योगस्त्वं वह्ने सर्वमयस्तथा स्वधा समेत यज्ञपुरुषाय नमः। वस्त्रयुग्मं समर्पयामि। ॐ देवतादानवा यक्षाभैत्या गन्धर्वराक्षसाः मानसाः पशवा वृक्षा मृगपक्षसंसुमाः स्वाहा स्वधा समेत यज्ञपुरुषाय नमः। यज्ञसूत्रं समर्पयामि। ॐ आप्यायन्ते त्वया सर्वे सम्बध्यन्ते च पावकाः त्वत्त एवाद्भवन्यान्ति त्वय्यन्ते च तथालयम् स्वाहा स्वधा समेत यज्ञपुरुषाय नमः। आभरणं समर्पयामि। गन्धं वाक् अपसृजसि देवत्वं त्वमस्य पुनरेवताः पच्यमानास्त्वयाताश्च प्राणिनां पुष्टिकारणम्
चतुरादिषु अवष्टम्भोऽसि तरुषकाभिर्यं त्वं महीं प्रति स्वाहा स्वधा समेत नित्यपुरुषाय नमः अलङ्कारार्थम् अलङ्काराणि समर्पयामि ॐ जगद्रवत्वं भगवान् जगरूपे तथा निले व्यापत्वेन तथैवाग्नेन भस्मात्मा व्यवस्थितः आभरणानि समर्पयामि ॐ त्वमग्रे सर्वभूतानामन्तःस्तरसि पालयन् त्वामेकमाः कवयस्त्वामाः त्रिविधं पुनः स्वाहा स्वधा समेत यज्ञपुरुषाय नमः ॐ अग्रजे नमः ॐ वैश्वानराय नमः ॐ वह्नये नमः ॐ वीर्यहोत्रे नमः ॐ धनञ्जयाय नमः ॐ नृपेदये नमः ॐ निर्ज्वलाय नमः ॐ जातवेदाय नमः ॐ तनूनमाते नमः ॐ बर्हिष्टुष्टे नमः ॐ कृष्णवर्त्मने नमः ॐ शोधिष्केशाय नमः ॐ मुषर्बुदाय नमः ॐ आश्रयाय नमः ॐ बृहद्भानवे नमः ॐ वृषाणवे नमः ॐ पावकाय नमः ॐ अनलाय नमः ॐ रोहिताय नमः ॐ अश्वाय नमः ॐ वायुसखाय नमः ॐ शिखिवाहनाय नमः ॐ सुषुक्षणये नमः ॐ हिरण्यरेताय नमः ॐ भुजत्पुधरे नमः ॐ हव्यवाहनाय नमः ॐ अग्रजे नमः ॐ हुतमहाय नमः ॐ हुताशने नमः ॐ कृष्णवर्त्मने नमः ॐ देवमुखाय नमः ॐ सप्तजिह्वाय नमः ॐ वैश्वानराय नमः ॐ जातवेदसे नमः धूपम् ॐ त्वावदेहि जगत्सर्वं सज्जानश्चात्मकाशना तुभ्यं कृत्वा द्विजः पूजां स्वकर्मविहितां गतिम् स्वाहा स्वधा समेत यज्ञपुरुषाय नमः धूपम् आघ्रापयामि ॐ त्वामष्टधा कल्पयित्वा यज्ञवाहमकल्पयन् त्वया दृष्टमिदं विश्वं वदन्ति परमर्षयः परिवार समेत यज्ञपुरुषाय नमः दीपं दर्शयामि धूपदीपानन्दनं शुद्ध आचमनीयं समर्पयामि नैवेद्यं ददामि ॐ प्रयाजहव्यकव्याद्यै स्वधा स्वाहाभ्युदीरणात् परिणामात्मवीर्याः प्राणिनाममलार्चिता ॐ दहन्ति सर्वभूतानि तथा निष्क्रम्य हेतयः जातवेदस्तवैवेयं विश्वसृष्टिमहाच्युते तवैव वेदकं कर्म सर्वभूतात्मकं जगत् नमस्ते रलपिङ्गाच्च नमस्ते स्तुहुताशना पावकाच्च नमस्ते स्तु नमस्ते हव्यवाहना त्वमेव भक्तवेदानां पादनात् विश्वपावकः शस्यानां पाकजस्तात् त्वं वोष्टात्वं जगदस्तथा त्वमेव मेधस्त्वं वायुस्त्वं बीजं शस्ये हुतहेतुकम् घोषाय सर्वभूतानां भूतभव्यभवाह्यसि त्वं ज्ञानः सर्वभूतेषु त्वमादित्यो विभावसुः त्वं दधारात्रिरुभे सन्ध्ये तथा भवान् हिरण्यरेतास्त्वं वह्ने हिरण्योद्भवकारणम् हिरण्यगर्भस्तभकार हिरण्यसदृशप्रभुः त्वं मुहूर्तं क्षणस्तत्त्वं त्वं त्रुतिस्त्वं तथा नवः आकाष्ठा
सजानः पाहि पापेभ्य ऐहिकाच्च महाभयात् ॐ रवर्णायादित्वा प्राणिनां रोगदाहिका सजानः पाहि पापेभ्य ऐहिकाच्च महाभयात् पुलिङ्गिनी च जातिह्वा यतः सकलपुत्तनाः सजानः पाहि पापेभ्यः ऐहिकाच्च महाभयात् पिङ्गाक्षरो हि तग्रीव कृष्णवर्णहुदाशना त्राहि मां सर्वदोषेभ्यः संसारा दुर्धरेः महाम् अग्रे सर्वभूतानां समुद्भूतविभावसो प्रसीदः व्यवाहाच्च अभिष्टुतमयाव्यया वन्निरजञ्जरोपस्तबद्धिमान् दुष्प्रसहातीव्रः त्वमव्ययं देवमशेषदानं समूर्तिकाहं च तथाति वीर्यः सत्त्वमशेषसत्त्व हृत्पुण्डरीकस्त्वमनन्तरेत्यं त्वजाततं विश्वमिदं जराजरं हुताशनैको बहुधा त्वमत्र त्वमत्रयस्य गिरिवाहसुन्दरा नमस्तसोमार्कमहद्दिवाखिलम् महारथेजं जगतं जगतं च मानवो भवान् विभूत्या परयाकरे स्थितः रणस्त्वमिति सदा सभा सदाभिपूज्ये महाक्रमौ निगमपरैर्महर्षिभिः अभिष्टुतः प्रवसित सोममध्वरे वशकृतान्यपि च हरींषि भूतये संवित्रैस्तततमेत्यसे पदार्थं वेदाङ्गेष्वभसकलेषु वेगसे त्वम् पद्धेतोर्यजनपदायनात्रिगेन्द्रा वेदाङ्गान्यधिगमयन्ति सर्वकाले ब्रह्माय जनमनैस्तथैव विष्णो भूतेश सुपरसुरपति सुपरसुरपतिर्यमनागदेशः सूर्येन्दु सकलसुरासुरश्च हव्यैः सन्तोष्ट्याभिमतफलान्यथाप्नुवन्ति परममहामघातदष्टं संसृष्टं तव शुचितायते समस्तम् स्नानानां परममतीव भस्वदा सत्सन्ध्यायां मुनिभिरतीव सेव्यसे बलो అయ్యా నమస్కారం చేసుకుని చెప్పండి ప్రసీద వన్హే ప్రసీద వందే వన్హే వందే వన్హే వన్హే అంటే అండి ప్రసీద వందే శుచి నామధేయః నామధేయః ప్రసీద వాయో ప్రసీద వాయు విమలాతి దీప్తే విమలాతి దీప్తే దీప్తే ప్రసీదమే ప్రసీదమే పావక పావక వైద్యుతాద్యః